ईपीजी पाठशालायाम् अत्र समेषां स्वागतं। मम नाम डॉक्टर विष्णुपदमहापात्र अस्ति। अहम् एव अत्र श्री लाल बहादुर राष्ट्रीय संस्कृत विद्यापीठे न्यायवैशेषिक विभागे सहायकाचार्य पदेन कार्यरतो अस्मि। अद्य तु मदीय पाठ्यक्रमः द्वितीयः। आदौ पूर्वपाठ्यक्रमे अस्माभिः प्रत्यक्षपूर्वकम् अनुमानम् इति विषयम् उररीकृत्य पाठः पाठितः पठितश्च। अद्य तु निर्धारित विषयेषु नाम न्यायसिद्धान्तमुक्तवल्याः अनुमानखण्डान्तर्गतेषु अनुमितिस्वरूपं तत्र च परामर्शस्वरूपम् इति विषयद्वयं स्वीकृत्य अद्य पाठः प्रारभ्यते। तत्र एवं भवति, प्रमाणाधीना प्रमेये सिद्धिर्भवति, प्रमाणमन्तरा च प्रमेयस्य सिद्धिर्न भवति इति कृत्वा न्यायसूत्रकारैः आदौ प्रमाणपदार्थस्य उल्लेखः कृतः। तच्च प्रमाणं न्यायमते प्रत्यक्षानुमान उपमान शब्दभेदात् चतुर्विधम् उक्तं च सूत्रकारेण प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि। चतुर्विधेषु प्रमाणेषु प्रत्यक्षं तु कारणं भवति, अनुमानं तु कार्यं भवति। अतः उपजीव्य उपजीवक भाव संगत्या नाम उपजीवकत्वं नाम कार्यत्वम्, उपजीव्यत्वं च कारणत्वम्। तर्हि उपजीव्यत्वं प्रत्यक्षे अस्ति, अनुमाने च उपजीवकत्वं कार्यत्वम् अस्ति इति कृत्वा कार्यकारणभावसंगत्या प्रत्यक्षनिरूपणानन्तरं तु अनुमानं निरूपयितुम् आरभते न्यायसिद्धान्तमुक्तावलिकारैः विश्वनाथैः। तत्र आदौ तैः प्रतिज्ञातं व्यापारस्तु परामर्शः करणं व्याप्तिधीर्भवेत् अनुमायाम् ज्ञायमानं लिंगं तु करणं नहि अनागतादिस् लिंगेन न स्यात् अनुमितिस्तदा। तत्र अनुमितेः करणम् अनुमानं भवति। यावत् कालपर्यन्तम् अनुमितेः स्वरूपं ज्ञातुं नैव शक्यते तावत् कालपर्यन्तम् अनुमानस्यापि ज्ञानं नैव संभवति। इत्यतः आदौ अनुमितेः स्वरूपं ज्ञातव्यम् इति धिया तत्र अनुमितेः स्वरूपं शास्त्रज्ञैः न्यायज्ञैः उक्तं परामर्शजन्यं ज्ञानम् अनुमितीति। तत्र परामर्शजन्यं ज्ञानमिति अनुमितिलक्षणस्वीकारे किं भवति, परामर्शजन्यं यद् ज्ञानं तद् अनुमिति भवत्येव, परन्तु तत्र ज्ञानपदानुपादाने परामर्शध्वंसे अतिव्याप्ति। कुतो इति चेत् स्वध्वंसं प्रति स्वस्य कारणत्वस्वीकारात्। घटध्वंसं प्रति घटस्य यथा कारणत्वं स्वीक्रियते, यदि घटस्य उत्पत्तिः एव न स्यात् तर्हि घटध्वंस कथं भवितुमर्हति। तर्हि घट उत्पत्त्यनन्तरं तु घटस्य ध्वंसः भवति इति कृत्वा घटध्वंसं प्रति घटस्यैव कारणत्वं स्वीक्रियते। अर्थात् आदौ घटस्य उत्पत्तिः तदनन्तरं तु घटस्य ध्वंसः। तर्हि ध्वंसाप्यवहित पूर्ववर्तित्वेन घटस्य स्थितिः अपेक्षिता भवति। तर्हि घटध्वंसं प्रति घटस्य पूर्वभावित्वेन कारणत्वम् अस्माभिः स्वीक्रियते। अतः स्वध्वंसं प्रति स्वस्य कारणत्वात् परामर्शध्वंसं प्रति परामर्शस्य कारणत्वात् परामर्शजन्यत्वात्। अतः परामर्शजन्यत्वमिति अनुमितिलक्षणं स्वीक्रियते चेत् तर्हि परामर्शध्वंसे अतिव्याप्ति, यतो हि परामर्शध्वंसस्यापि परामर्शजन्यत्वात्। अतः परामर्शध्वंसे अतिव्याप्ति परिहाराय तत्र ग्रंथकारैः ज्ञानं पदमुपात्तम्। तर्हि ज्ञानं पदमिति उपादानेन
परामर्शजन्यस्य ध्वंसस्य संभवेपि ध्वंस पदार्थः नैव ज्ञानस्वरूपः स च ध्वंस अभावात्मको भवति। अतएव परामर्शध्वंसे अतिव्याप्ते परिहारार्थं शास्त्रज्ञै न्यायज्ञै परामर्शलक्षणे ज्ञानपदम् उपात्तम्। परन्तु एतादृशलक्षण स्वीकारेपि परामर्शजन्यत्वे सति ज्ञानत्वमिति अनुमिते लक्षण स्वीकारेपि परामर्श अनुव्यवसाये भवति अतिव्याप्ति। कुत इति चेत् पर्वतो वन्यमान् धूमाद् इति स्थले वन्यव्याप्य धूमवान् पर्वत इति परामर्शस्य आकारो भवति। तादृश परामर्शजन्यं ज्ञानं पर्वतो वन्यमान् इत्याकारिका या अनुमिति भवति तथैव परामर्श विषयक ज्ञानवान अहम अर्थात वन्यव्याप्य धूमवान् पर्वत इत्याकारक परामर्श विषयक ज्ञानवान अहम इत्याकारक परामर्श अनुव्यवसायोपि परामर्शजन्यो भवति। अतः परामर्शजन्य ज्ञानत्वं परामर्शानुव्यवसाये सत्वात् भवति परामर्शानुव्यवसाये अतिव्याप्ति तदर्तिव्याप्ते परिहारार्थं किं कर्तव्यम् इति जिज्ञासया शास्त्रकारै उच्यते। हेत्वविषयकत्वमपि परामर्शलक्षणे विशेषणीयम्। तथा च हेत्वविषयकत्वे सति परामर्शजन्यं ज्ञानम् अनुमितीति अनुमितेः पर्यवसितलक्षणं भवति। परन्तु हेत्वविषयकत्व इति विशेषणदानेन कथं तत्र अतिव्याप्ति परिहर्तुं शक्यते इति जिज्ञासा उच्यते। यथा परामर्शो भवति वन्यव्याप्य धूमवान् पर्वतः इति परामर्श भवति तादृश परामर्श ज्ञानस्य विषया भवन्ति वह्नि धूमः पर्वतश्च। एते विषयाः तत्र परिगणिताः सन्ति। परन्तु अनुमितौ ये विषयाः सन्ति तत्र तु वह्नेः पर्वतस्य च ग्रहणं भवति अन्येषां विषयाणां तत्र परिगणनं नास्ति। तर्हि परामर्शव्यवसाये वन्यव्याप्य धूमवान् पर्वत इति परामर्शज्ञाने ये विषयाः सन्ति तेषामेव विषयाणां परामर्श अनुव्यवसाये भासमानत्वात् तत्र च अनुव्यवसाये हेतुरोपि विषयत्वात् हेतु अविषयकत्वं न जातमिति कृत्वा परामर्श अनुव्यवसाये अतिव्याप्ति परिहारार्थं हेतु अविषयकत्वे सति परामर्शजन्य ज्ञानत्वम् अनुमितेः लक्षणं फलितं भवति। अनुमितौ हेतु विषयत्वं नास्ति। नाम हेतु अविषयकं यत् परामर्शजन्यं ज्ञानं पर्वतो वन्यमान् इति पर्वतवन्यमान् धूमात् इति स्थले अनुमितिर्भवति इति कृत्वा तत्रैव परामर्शजन्य ज्ञानत्वस्य अनुमितौ एव लक्षणं गच्छति इति कृत्वा परामर्शजन्य ज्ञानत्वमेव अनुमिते लक्षणं स्वीकार्यं न तु परामर्शजन्य ज्ञानत्वम् एव अनुमिते लक्षणं स्वीकार्यं किन्तु हेतु अविषयकत्वे सति परामर्शजन्य ज्ञानत्वमेव अनुमिते लक्षणं स्वीकार्यं। हेतु अविषयकत्वे सति परामर्शजन्यं ज्ञानत्वमिति अनुमिते यद् लक्षणं साधितं परामर्शाभ्यवैतोत्तर जायमाना या अनुमिति भवति तत्र अनुमितौ अनुमितित्व जाति अस्ति न वा इति जिज्ञासायां नैयायिकैः उच्यते अनुमितौ अनुमितित्व जाति समवाय संबंधेन विद्यते एव। कथमिति चेत् अनुमिति विषयक ज्ञानवान अहम बा अनुमिति ज्ञानानन्तरम् अनुमितेः अनुव्यवसाय दर्शनात् अनुव्यवसायस्य प्रत्यक्ष सिद्धत्वात् अनुमितत्वं जाति इति नैयायिकैः स्वीक्रियते। अनुमित्यनन्तरम् अनुमिनोमि इत्याकारक अनुव्यवसायस्य सिद्धत्वात् अनुव्यवसाय प्रत्यक्ष सिद्धत्वेन तेनैव अनुमितौ अनुमितित्व जाति स्वीक्रियते। एवंच किं भवति अनुमिति ज्ञान रूपं भवति। नाम ज्ञानं तत्र तु द्विविधम् इति शास्त्रकारे प्रतिपादितं स्मृति अनुभव भेदात्। अनुभवश्च प्रत्यक्षानुमिति उपमिति शाब्दभेदेन चतुर्विधा भवति। एतादृशी चतुर्विधा या अनुभूति भवति सापि बुद्धिरूपा एव भवति। अतः अनुमितेः ज्ञानरूपत्वात् अनुमितौ ज्ञानत्वमपि समवाय संबंधेन तिष्ठति। यतो हि जाति तु समवाय संबंधेन द्रव्य गुणकर्मसु तिष्ठति। सत्तावन्तस्त्रयस्ताद्या इति
कारिका प्रतिपादनात् ज्ञायते यदि सत्ताख्या जाति सामान्य रूपा जाति समवाय संबंधेन द्रव्ये गुणे कर्मणि च तिष्ठति तर्हि अनुमितेरपि ज्ञान रूपत्वात् बुद्धि रूपत्वात् तत्रापि समवाय संबंधेन ज्ञानत्वं नाम अनुमितित्वं जाति तिष्ठति इति कृत्वा अनुमितित्व जाति सिद्ध्यति इति नैयायिकानाम् आशयः। एवञ्च हेत्व विषयकत्वे सति परामर्शजन्यं ज्ञानत्वमिति अनुमिते यद् लक्षणं नैयायिकैः साधितं तत्र च संशयोत्तर प्रत्यक्षे अतिव्याप्ति वारणाय तत्र अनुमिति लक्षणे पक्षतायापि निवेशः कर्तव्येति रीत्या इति धिया च मणिकारैः हेत्व विषयकत्वे सति परामर्शजन्यं ज्ञानमिति अनुमिति लक्षणम् उपेक्ष्य व्याप्ति विशिष्ट पक्षधर्मता ज्ञानजन्यं ज्ञानम अनुमिति इति अनुमिते लक्षणं तैः प्रतिपादितं। तत्र च हेत्व विषयकत्वे सति परामर्शजन्य ज्ञानत्वम् इति यत् अनुमिते लक्षणम् अस्माभिः कृतं किमर्थं कृतमिति धिया तत्र परामर्श अनुव्यवसाये अतिव्याप्ते परिहारार्थम् अस्माभिः हेत्व विषयकत्वम् अनुमिति लक्षणे विशेषितम्। अर्थात परामर्शजन्य ज्ञानत्वस्य अनुमिति लक्षण स्वीकारे परामर्शानुव्यवसाये भवति अतिव्याप्ति यतो हि परामर्श विषयक ज्ञानवान अहम इत्याकारक अनुव्यवसाये परामर्शजन्यत्वस्य विद्यमानत्वात् भवति अतिव्याप्ति तदतिव्याप्ते परिहारार्थम हेत्व विषयकत्वम् इति पदं प्रदत्तम्। परन्तु तत्र व्यवसाय अनुव्यवसायको भेदः इति जिज्ञासायां तत्र तद्घटित पदार्थानामपि ज्ञानम् अपेक्षितम् इति धिया व्यवसायं तु अयं घट इति प्रत्यक्षात्मकं ज्ञानम् ज्ञान विषयकं ज्ञानं यद् भवति तदेव अनुव्यवसायो भवति। अर्थात अयं घट इति चक्षु संयोगाद्यनन्तरम् अयं घट इति प्रत्यक्षानन्तरं घट विषयक ज्ञानवान अहम इत्याकारकं यद् ज्ञानं जायते तदेव अनुव्यवसायात्मकं ज्ञानं भवति इति नैयायिकानां सिद्धान्तः। एवञ्च व्याप्ति विशिष्ट पक्षधर्मता ज्ञानजन्यं ज्ञानम् इति यद् अनुमिते लक्षणं प्रतिपादितं तर्हि अनुमिते लक्षणज्ञानात् पूर्वं लक्षणस्य किं स्वरूपम् इत्यपि ज्ञानम् अपेक्षितं भवति। अत एव नैयायिकैः असाधारणो धर्मलक्षणमिति लक्षणस्य लक्षणं प्रतिपादितं। नाम असाधारणो धर्मः लक्षणमिति यथा गोशासनावत्वं गवेः असाधारण धर्मः शासनावत्वं गोपदार्थम् अतिरिच्य कुत्रापि शासनावत्वस्य असत्वात् गवीरेव शासनावत्वस्य विद्यमानत्वात् शासनावत्वम् एव गो असाधारण धर्मो भवति। अतएव असाधारण धर्म लक्षणमिति लक्षणं स्वरूपं नैयायिकैः प्रतिपादितम्। एवञ्च असाधारण्यं तत्र तु लक्ष्यतावच्छेदक समन्वयतत्वं भवति। अर्थात लक्ष्ये जो धर्म भवति सा एव लक्ष्यता भवति तस्याः लक्ष्यतायाः अवच्छेदको नियामको धर्मो यः स लक्ष्यतावच्छेदक धर्मो भवति। समन्वयतत्वं तु तद्व्याप्यत्वे सति तद्व्यापकत्वं बोध्यम्। अत्र तु गौ लक्ष्यो भवति गोत्वं च लक्ष्यतावच्छेदकं भवति। यत्र गोत्वं विद्यते तत्र शासनावत्वमिति विद्यते यत्र शासनावत्वं तत्रापि गोत्वं विद्यते इति शासनावत्वं लक्ष्यतावच्छेदकत्वस्य गोत्वस्य समन्वयतत्वात् शासनावत्वमेव गोर्लक्षणं फलितं भवति। एवञ्च लक्षणस्यापि लक्षणं प्रतिपादयन्ति नैयायिकाः। तदेव लक्षणं भवति यत्र अव्याप्ति अतिव्याप्ति असंभव इति दोषत्रय शून्यं भवति तदेव लक्षणं भवति। नाम अव्याप्तिरहितत्वे सति अतिव्याप्तिरहितत्वे सति असंभवरहितत्वम् एव इति दोषत्रय शून्यत्वमेव लक्षणं फलितं भवति। तत्र का नाम अव्याप्ति जिज्ञासायाम् उच्यते लक्ष्यैकदेशावृत्तित्वम् अव्याप्ति यथा गोकपिलत्वं कपिलत्वाभाववती शुक्लगवी लक्ष्यैकदेशावृत्तित्वम् इति कथनेन
लक्ष्यः गौ, लक्ष्य एकदेशः भवति, शुक्ल गौ भवति, तत्र कपिलत्वस्य अभावात् लक्ष्यैकदेशावृत्तित्वस्य संभव लक्षणस्य समन्वयात् भवति अव्याप्ति। अतएव कपिलत्वं गोत्वमिति गोलक्षणं वक्तुं न शक्यते। यतः कृष्ण गौ इति उच्यमानेन किं भवति? गौ शुक्लोपि भवति, रक्तोपि भवति, कृष्णोपि भवति। तर्हि लक्ष्यैकदेशे शुक्ले गवी कृष्णरूपलक्षणस्य असत्वात् भवति अव्याप्ति। अतः कृष्णत्वं कपिलत्वं शुक्लत्वं वा गौर्लक्षणं कर्तुं नैव शक्यते। अतएव अव्याप्तेः परिष्कारं भूतं लक्षणं भवति लक्ष्यतावच्छेदक समानाधिकरण अत्यंताभाव प्रतियोगित्वम्। अत्र लक्ष्य गौ, लक्ष्यता कवि, लक्ष्यतावच्छेदकं गोत्वं, लक्ष्यतावच्छेदक समानाधिकरण अत्यंताभावः कपिलत्वाभावः। कुत्र अस्ति? शुक्लगवी अस्ति। नाम लक्ष्यतावच्छेदक गोत्वावच्छिन्न शुक्लगवी कपिलत्वाभाव विद्यते। अतः कपिलत्वाभावस्य प्रतियोगी कपिलत्वं भवति इति कृत्वा कपिलत्वं न गौर्लक्षणं, यतो हि लक्ष्यतावच्छेदकावच्छिन्न लक्ष्यतावच्छेदक समानाधिकरण अत्यंताभाव प्रतियोगित्वस्य तत्र विद्यमानत्वात् कपिलत्वं न गौर्लक्षणम्। एवञ्च अतिव्याप्तेः लक्षणं तावत् अलक्ष्यवृत्तित्वे सति लक्ष्यवृत्तित्वं, यथा गौर्न शृङ्गित्वं लक्षणम्। गौर यदि सिंगित्वमिति लक्षणं स्वीक्रियते तर्हि अतिव्याप्ति भवति। कुतः चेत् लक्ष्यवृत्तित्वे सति गविवर्तमानत्वे सति गवेतरेषु महिषादिषु शृङ्गित्वस्य विद्यमानत्वात् शृङ्गित्वं न गौर्लक्षणं, यतो हि गवि तु शृङ्गित्वं विद्यते एव, परन्तु गोइतरेषु महिष्यादिषु शृङ्गित्वस्य विद्यमानत्वात् तत्रापि शृङ्गित्वलक्षणस्य आक्रान्तत्वात् भवति अतिव्याप्ति। अतः गौर्न शृङ्गित्वं लक्षणम्। अतिव्याप्ते परिष्कृतं लक्षणं भवति लक्ष्यतावच्छेदक सामानाधिकरण्ये सति लक्ष्यतावच्छेदकावच्छिन्न प्रतियोगिताक भेद सामानाधिकरण्यम्। लक्ष्यतावच्छ सामानाधिकरण्यत्वं नाम लक्ष्यतावच्छेदकाधिकरणत्वं, लक्ष्यतावच्छेदकं गोत्वं, गोत्ववत् गौ तत्र शृङ्गित्वं विद्यते। एवञ्च लक्ष्यतावच्छेदकावच्छिन्न प्रतियोगिताक भेदः गौर्न इत्याकारक भेदः कुत्र विद्यते? महिषादौ विद्यते। तत्रापि शृङ्गित्वस्य विद्यमानत्वात् शृङ्गित्वं न गौर्लक्षणम्। एवञ्च असंभवस्य लक्षणं भवति लक्ष्यमात्रावृत्तित्वं, यथा एकसपवत्वं गोत्वमिति। कुत्रापि गवी एकसपवत्वस्य अभावात्, यतो हि एकसपवत्वं तु अश्वादौ वर्तते, गर्धवादौ वर्तते, न तु गवी। अतएव एकसपवत्वं न गौर्लक्षणं, तत्र असंभव दोष दुष्टत्वात्। तस्य परिष्कृतं लक्षणं भवति लक्ष्यतावच्छेदक व्यापकीभूताभाव प्रतियोगित्वम् असंभवत्वमिति। लक्ष्यतावच्छेदकं गोत्वं तद् व्यापकीभूताभाव प्रतियोगित्वस्य व्यापकीभूताभाव एकसपवत्वाभाव, अर्थात् लक्ष्यतावच्छेदक गोत्वस्य व्यापकीभूतो अभावः एकसपवत्वाभावः, तस्य प्रतियोगित्वस्य एकसपवत्वे सत्वात् इदम् एकसपवत्वं लक्षणं न गौर् भवति, यतो हि तत्र असंभव दोष ग्रस्तत्वात्। अतएव लक्षणस्य स्वरूपं भवति अव्याप्तिरहितत्वे सति अतिव्याप्तिरहितत्वे सति असंभवरहितत्वं तत्र लक्षणमिति। नाम अव्याप्तिरहितत्वे सति अतिव्याप्तिरहितत्वे सति असंभवरहितत्वे सति असाधारणो धर्मो लक्षणमिति वक्तुं शक्यते। तच्च लक्षणं गौर शासनावत्वमेव लक्षणं भवितुम् अर्हति। तथैव अत्रापि प्रकृतेऽपि व्याप्ति विशिष्ट पक्षधर्मताज्ञानजन्यं ज्ञानमेव अनुमितिर्लक्षणं फलितं भवति। तत्र केचन नव्यन्याये पारिभाषिकाः शब्दाः प्रयुज्यन्ते, यथा प्रतियोगी शब्दः, अनुयोगी शब्दः, व्याप्य शब्दः, व्यापक शब्दः। इमे शब्दाः नव्यन्याये
पारिभाषिकभूताः सन्ति। तेषामपि परिज्ञानम् अपेक्षितं विद्यते, तत्तु सामान्यतया अत्र उपस्थाप्यते। प्रतियोगी नाम यस्याभावः स प्रतियोगी। यदि घटाभाव गृह्यते तर्हि घटाभावस्य प्रतियोगी घटः भवति। यत्र गृह्यते यदि भूतले गृह्यते यस्मिन् गृह्यते स अनुयोगी भवति। अर्थात घटाभावद् भूतलमिति उच्यमानेन घटाभावस्य प्रतियोगी घटः, यत्र भूतले गृह्यते भूतलं च अनुयोगी भवति। अतएव प्रतियोगिनः लक्षणं भवति यस्याभावः स प्रतियोगी, अनुयोगिनश्च लक्षणं भवति यत्र गृह्यते तदेव अनुयोगी। नाम जो अभाव यत्र गृह्यते तद अनुयोगी। व्यापक पदार्थ नाम तद्वन्निष्ठ अत्यंताभाव अप्रतियोगित्वं व्यापकत्वं। बन्ने व्याप्य धूम भवति, व्यापकश्च बन्नी भवति। यतोहि अधिकदेशवृत्तित्वं व्यापकत्वं, न्यूनदेशवृत्तित्वं व्याप्यत्वं। धूमाभावस्थले अयगोलकादौ बन्ने सत्वात्, अतः बन्नौ व्यापकत्वं स्वीक्रियते, धूमस्य च व्याप्यत्वं स्वीक्रियते। नाम बन्ने तत्र व्यापको भवति, धूमः व्याप्यो भवति। कुतः चेत् धूमाधिकरणे पर्वते विद्यमान जो अभावः बन्यभावो ग्रहीतुं नैव शक्यते, अपि तु घटाद्यभाव एव ग्रहीतुं शक्यते। तर्हि धूमाधिकरण पर्वतवृत्त्यत्यन्ताभाव घटाभाव एव, न तु वन्यभावः। अतः घटाभावस्य प्रतियोगी घटः, अप्रतियोगी वन्य भवति इति धूमस्य व्यापको वन्य भवति। एवञ्च वन्ये व्याप्य धूमो भवति इति व्याप्य व्यापक शब्दानां न्यायशास्त्रे पारिभाषिक रूपेण तत्र प्रयोगः दृश्यते। एवञ्च अन्यूनानतिरिक्त वृत्ति धर्म अवच्छेदक भवति। यथा पृथिव्यां समवाय संबंधेन पृथिवीत्वं विद्यते, पृथिव्या अवच्छेदको धर्मः पृथिवीत्वं। पृथिव्या अतिरिच्य अन्यत्र कुत्रापि समवाय संबंधेन पृथिवीत्वं नैव तिष्ठति। घटत्वमपि घटम् अतिरिच्य समवाय संबंधेन न कुत्रापि तिष्ठति इति कृत्वा घटस्य अवच्छेदको धर्मः घटत्वमेव। अनया रीत्या कार्यतावच्छेदको धर्म कारणतावच्छेदको धर्मोऽपि अस्माभिः गृह्यते। यथा घट कार्यं भवति, कथमिति चेत् कपालेन घटस्य उत्पत्तिर्भवति, तर्हि कारणं तत्र कपालं भवति, कार्यं च घटः भवति। तर्हि कार्यतावच्छेदकं घटत्वं, कारणतावच्छेदकं कपालत्वं भवति इति धिया कारणतावच्छेदक धर्म, कार्यतावच्छेदक धर्म, प्रतियोगितावच्छेदक धर्म, अनया रीत्या तु अवच्छेदक शब्दस्य प्रयोगः दृश्यते। तस्य लक्षणं तु अन्यूनानतिप्रसक्त धर्मो अवच्छेदक इति। एतेषां पदार्थानां तु अत्र यथामति स्वल्परूपेण अत्र स्वरूपं मया उपस्थापितं। सम्प्रति तु मुक्तावली ग्रंथे प्रतिपादित अनुमिति तत्वानाम् अत्र विचारः उपस्थाप्यते। तत्र मुक्तावलीकारे आदौ उक्तं व्यापारस्तु परामर्शः, करणं व्याप्तिधीर्भवेत् अनुमायां। नाम अनुमितौ व्याप्तिज्ञानं करणं, परामर्शो व्यापारः, अनुमिति प्रमा च फलं भवति। ज्ञायमानं लिंगं तु करणं नहीं, ज्ञायमान लिंगस्य अनुमितौ करणत्वं नाङ्गीक्रियते। कुतः चेत् अनागतादिलिंगेन न स्यादनुमितिस्तदा। तदनन्तरं तु स्वयं मुक्तावलीकारः प्रतिपादयति अनुमितौ व्याप्तिज्ञानं करणं परामर्शो व्यापारा। तथा हि जेन पुरुषेण महानसादौ धूमे वह्निव्याप्ति गृहीता पश्चात् स एव पुरुषः कश्चित् पर्वतादौ अविच्छिन्न मूलां धूमरेखां पश्यति, तदनन्तरं धूमो वह्निव्याप्य एव व्याप्तिं स्मरति, तदनन्तरं वह्निव्याप्य धूमवान् अयं पर्वत इत्याकारक परामर्श तस्यैव पुरुषस्य भवति, तदनन्तरं पर्वतो वह्निमान् इति अनुमिति तस्यैव पुरुषस्य जायते। तर्हि अनुमितो व्याप्तिज्ञानं करणमिति उच्यते चेत् तस्य करणस्य किं लक्षणम् इति जिज्ञासायाम् उच्यते व्यापारवद असाधारणं करणं करणमिति। अर्थात जेतु
आदौ व्याप्तिज्ञानं तदनन्तरं तु परामर्शः तदनन्तरं तु अनुमिति स्वीक्रियते। तेषां मते व्याप्तिज्ञानेनैव परामर्शस्य उत्पत्ति तदनन्तरं तु परामर्शद्वारैव अनुमिते उत्पत्ति इति कृत्वा व्यापारवद असाधारणकारणत्वं व्याप्तिज्ञाने अस्ति कृत्वा व्याप्तिज्ञानस्यैव करणत्वं नव्यनैयायिकैः साधितम्। ये तु फलायोगव्यवच्छिन्नं कारणं करणमिति वदन्ति तेषां मते तु नाम उद्योतकरादि प्राचीनानां मते तु परामर्शस्यैव करणत्वं तस्यैव अनुमानत्वम्। अतएव प्राचीन न्याय ग्रंथेषु दृश्यते लिंग परामर्शो अनुमानम इति। तर्हि अनुमितौ व्याप्ति ज्ञानं करणं भवति। परामर्शश्च व्यापार भवति। व्यापारस्य किं लक्षणम् इति जिज्ञासायाम् उच्यते। तज्जन्यत्वे सति तज्जन्यजनकः व्यापारः। नाम व्याप्तिज्ञानजन्यत्वे सति व्याप्तिज्ञानजन्यो यः सः एव जनकः व्यापारो भवति। नाम व्याप्तिज्ञानजन्या अनुमिति भवति। व्याप्तिज्ञानजन्या या अनुमिति तस्य जनकः परामर्शो भवति। अनेन क्रमेण परामर्श एव व्यापारत्वम् आगच्छति। व्याप्तिज्ञानजन्या अनुमिति भवति। व्याप्तिज्ञानजन्या अनुमितेः यः जनकः स एव परामर्शः। ईश्वरेच्छादौ अतिव्याप्ति परिहारार्थं तत्र तज्जन्यत्वे सतीति पदम उपपादनीयम्। अर्थात ईश्वरेच्छादौ तज्जन्यत्वे सति तज्जन्यजनकत्व व्यापार लक्षणस्य आक्रांत मा भवेत्। तदर्थं तु तज्जन्यत्वे सतीति विशेषण पदम उपादेयम्। दंडरूपादौ अतिव्याप्ति वारणाय तज्जन्य जनकत्वमिति विशेष्य दलम उपादेयम् इति कृत्वा तज्जन्यत्वे सति तज्जन्य जनकत्वं व्यापारत्वमिति व्यापारस्य लक्षणं फलितं भवति। तादृश व्यापार अनुमितिं प्रति परामर्श एव भवति। अर्थात अनुमितौ परामर्श व्यापारः। अनेन क्रमेण नैयायिकैः विशेषतः नव्यन्यायिकैः व्याप्तिज्ञानस्य करणत्वं परामर्शस्य च व्यापारत्वं अनुमितौ साधितं। तत्र मुक्तावलिकारैः प्रतिज्ञातं तदेव अत्र फलितम्। अनुमितौ व्याप्तिज्ञानं करणं परामर्शश्च व्यापारः अनुमिति प्रमा च फलं भवति। तर्हि अनुमितौ व्याप्तिज्ञानस्य करणत्वं स्वीक्रियते। ज्ञायमानलिङ्गस्य कथं करणत्वं नैव स्वीक्रियते। ज्ञायमानलिङ्गस्य अनुमितौ करणत्वमिति प्राचीनः उदयनाचार्याः वदन्ति। तेषाम् अयम् एव अभिप्रायः। लीनम् अर्थं गमयति इति लिङ्गम्। तर्हि लीनम् अर्थं बह्निं गमयति बोधयति। कः? धूमः बोधयति। अतः धूमः लिंगम भवति। तर्हि ज्ञान विषयभूतं यद् लिंगम तदेव अनुमितौ करणं भवेत्। का हानि इति जिज्ञासायां मुक्तावलिकारे उच्यते ज्ञायमान लिंगस्य करणत्वं ग्रहीतुं नैव शक्यते। कुत इति चेत् यदि ज्ञायमान लिंगस्य करणत्वं स्वीक्रियते यत्र यं पाकशाला बन्निमति आसीत् अतीतधूमात् तत्र लिंगाभावेपि धूमस्य अभावेपि यं पाकशाला बन्निमति आसीत् इत्याकारिकायाः अनुमितेः दर्शनात् ज्ञायमान लिंगस्य धूमस्य करणत्वं नैव स्वीक्रियते। अर्थात लिंगाभावेपि अनुमितेः पाकशालायां बन्यनुमितेः दर्शनात् लिंगस्य कारणस्य च अभावात् कारणाभावात् कार्यसत्वात्मक व्यतिरेक व्यभिचारो भवति।
एवंच यम पाकशाला बन्निमति भविष्यति भावी धूमात् तत्रापि धूमाभावेपि तत्र भावित्वेन अनुमितेः दर्शनात् लिंगस्य च तत्र अभावात् ज्ञायमान लिंगस्य धूमस्य असत्वात् भवति कारणाभावात् कार्यसत्वात्मक व्यतिरेक व्यभिचार अतः व्यभिचार बलात् लिंगस्य कारणत्वम् उपेक्ष्य व्याप्ति ज्ञानस्य करणत्वं नवीनैः स्वीक्रियते। व्याप्ति ज्ञानस्य कारणत्व स्वीकार्य च तत्र न व्यभिचारः। कुत इति चेत् कृष्णादिकं दृष्ट्वा पाकशालायां बन्नेर अनुमिति भवति, परंतु ज्ञानं तु आत्मनि समवाय संबंधेन धूमम अंतरा तु पाकशालायां कृष्णस्य असंभवात् तादृशं कृष्ण रूपं यद् जायते अत्र यद् दृश्यते तच्च धूमज्ञानम् अंतरा नैव संभवति। व्याप्ति ज्ञानानन्तरं तु परामर्शद्वारैव अनुमिति भवति इति कृत्वा परामर्शस्य किं स्वरूपम् इति जिज्ञासायां कारिकावलिकारे उच्यते। व्याप्यस्य पक्षपूर्तित्वधि परामर्श उच्यते। नाम व्याप्ति विशिष्टस्य धूमस्य पक्षेन सह यद् विशिष्ट वैशिष्ट्यावगायि ज्ञानं तदेव अनुमितौ जनकं भवति। कारिकावलिकारे किं कथितं? व्याप्यस्य पक्षपूर्तित्वधि परामर्श उच्यते। व्याप्यस्य नाम व्याप्ति विशिष्टस्य, पक्षवृत्तित्वधि पक्षवृत्तित्व ज्ञानम नाम व्याप्ति विशिष्टस्य धूमेन सह पर्वतवृत्तित्व ज्ञानम एव तत्र परामर्शः। उक्तं च मुक्तावल्यां व्याप्ति विशिष्टस्य पक्षेन सह विशिष्ट वैशिष्ट्यावगायि ज्ञानम अनुमितौ जनकम सच एव परामर्शः। अर्थात शुद्ध प्रकारत्वावच्छिन्ना या प्रकारता सा बन्नो विद्यते, विशेष्यता च पर्वते विद्यते। मध्ये या व्याप्ति धूमश्च विद्यते, उभौ प्रकारता विशेष्यता निरूपितौ स्तः। तथा च बन्नित्वावच्छिन्न प्रकारता निरूपित, व्याप्तित्वावच्छिन्न विशेष्यत्वाभिन्न प्रकारता निरूपित, धूमत्वावच्छिन्न विशेष्यत्वाभिन्न प्रकारता निरूपित, पर्वतत्वावच्छिन्न पर्वतनिष्ठ विशेष्यताशाली ज्ञानमेव परामर्श। तथैव विपरिणाम क्रमेणापि पर्वतत्वावच्छिन्न विशेष्यता निरूपित, धूमत्वावच्छिन्न प्रकारताभिन्न विशेष्यता निरूपित, व्याप्तित्वावच्छिन्न प्रकारत्वाभिन्न विशेष्यता निरूपित, बन्नित्वावच्छिन्न बन्निनिष्ठ प्रकारताशाली ज्ञानम परामर्श इति व्याप्ति विशिष्टस्य पक्षेन सह विशिष्ट वैशिष्ट्यावगायि ज्ञानम परामर्श एव भवति। सच परामर्श अनुमितौ जनकं भवति। अत्र किं नाम विशिष्ट वैशिष्ट्यावगायि ज्ञानम? तत्र एवं अवगंतव्यं विशिष्ट बुद्धौ विशेषण ज्ञानं कारणं भवति। यथा नीलो घटः, नील विशिष्ट घटः, यावत् काल पर्यन्तं नीलस्य ज्ञानं न भवति तावत् काल पर्यन्तं नील विशिष्ट घटः इत्याकारिका बुद्धिरपि भवितुं नार्हति। अतएव विशिष्ट बुद्धौ यथा नील ज्ञानस्य कारणत्वं विशेषभूतस्य नीलस्य कारणत्वं कल्प्यते, तथैव विशिष्ट वैशिष्ट्यावगायि बुद्धौ विशेषणतावच्छेदक प्रकारक ज्ञानस्यापि कारणत्वम् अंगीक्रियते। यथा रक्तदण्डवान् पुरुषः, तत्र पुरुषे विशेषणं दण्डः, दण्डे विशेषणं रक्तः। अतः रक्तत्वावच्छिन्न रक्त प्रकारिका बुद्धि यदि न स्यात् तर्हि रक्त विशिष्टो दण्डः तद्वैशिष्ट्यं पुरुषे भासते इत्याकारिका विशिष्ट बुद्धि भवितुं नार्हति। प्रकृतेऽपि बन्निव्याप्य धूमान् पर्वतः उत वा साध्यव्याप्य हेतुमान् पक्षः इत्याकारक यो हि परामर्श भवति स च परामर्श
विशिष्ट वैशिष्ट्यावगाही बुद्ध्यात्मको एव भवति। यतो हि तत्र वह्नि व्याप्ति विशिष्टो धूमः भवति, तद वैशिष्ट्यं च पर्वते भासते। अर्थात जो ये धूमः व्याप्ति विशिष्टः स एव धर्मः स एव धूमः पर्वत वृत्तिरपि भवति। अतः धूमे व्याप्ते वैशिष्ट्यं पक्षधर्मताश्च सद्भावात् वन्य व्याप्य धूमवान पर्वत इत्याकारकं विशिष्ट वैशिष्ट्यावय ज्ञानं फलितं भवति, तच्च अन्वितौ जनकं भवति। अत्र च परामर्शो द्विविधः भवति। पक्षे व्याप्यम अपरं च पक्ष्य व्याप्यवान। अर्थात पक्षे धूमः पक्षः धूमवान। पर्वतो वन्यमान धूमादित्यत्र पर्वते धूमः इत्याकारक धूम विशेष्य का पर्वत प्रकार का परामर्शः। अपरं च पर्वतो धूमवान पक्ष व्याप्यवान इत्याकारक जो ही परामर्शः, तत्र पक्ष विशेष्यः पर्वत विशेष्यः धूमश्च प्रकारः। यतो हि नैयायिकैः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दो बोधः एव नैयायिकैः अंगीक्रियते। एतेन ज्ञायते पक्षे धूम नाम पर्वते धूम इत्याकार का जो ही परामर्शः, अपरं च पर्वतो धूमवान पक्ष व्याप्यवान इत्याकार का जो ही परामर्शः, उभय परामर्शः अनुमितौ कारणं भवति। अनेन क्रमेण करणस्य लक्षणं व्यापारस्य लक्षणं परामर्शस्य कथं व्यापारत्वं तत्तु अत्र प्रतिपादितम्। एवञ्च परामर्शस्य किं स्वरूपं तत्र स्वरूप निर्वचन अवसरे विशिष्ट वैशिष्ट्यावगाही बुद्धौ कथं विशेषणतावच्छेदक प्रकार का ज्ञानस्य कारणत्वं कल्पितं विद्यते तदपि अत्र उपस्थापितम्। एवञ्च परामर्शस्य यद्दैविध्यं मुक्तावलिकारे उपपादितम्, अनुमितेश्च यद्दैविध्यं प्रतिपादितं तत्र परस्परजन्य जनक भावे जन्य जनक बोधे च यो हि व्यभिचार प्रसक्तः तस्य व्यभिचारस्य निवारणाय कथम अव्यवहितत्वं निवेशनीयं तदपि अत्र यथा सामर्थ्यं प्रतिपादितम्। एतदेव अत्र उपस्थाप्य अत्रैव उपसंहरामि, विरमामि। धन्यवादः। नमो नमः।